मदनातुरचेतसोऽन्वहं भवदङ्घ्रिद्वयदास्य काम्यया यमुनातटसीं निसैकतीं तरलाक्षो गिरिजां समार्चिचन् तव नाम कथारता समं सुदृशप्रातरुपागता नदीम् उपहारशतैरपूजयन् दयितो नन्दसुतो भवेदिति इति मासमुपाहितव्रता सरलाक्षीरभिवीक्षता भवान् करुणामृदुलो नदीतटं समयासीतदनुग्रहेच्छया नियमावसितौ निजाम्बरं तटसीमन्यवमुच्यता सदा यमुना जलखेलनाकुलाः पुरतः स्वामवलोक्य लज्जिताः त्रपयानमिताननास्वतो वनिता स्वं वरजालमन्तिके निहितं परिगृह्य भूरुहो विटपं त्वं तरसाधिरूढवान् इह तावदुपेत्य नीयतां वसनं वसुदृशो यतायतम् इति नर्मां मृदुस्मिते त्वयि ब्रुवति व्यामुमुहे वधूजनैः अयि जीवचिरं किशोरनस्तव दासीर्वशीकरोषि किम् प्रदिशाम्बरमम्बुजे क्षणे उदितस्त्वं सितमेव दत्तवान् अधिरुह्य तटं कृताञ्जलिः परिशुद्धा स्वगति निरीक्षताः वसनान्यखिलान्यनुग्रहं पुनरेवं गिरिमप्यदामुदा विदितं ननु वो मनीषितं वदितारस्विह योग्यमुत्तरम् यमुनापुलिने सचन्द्रिका क्षणदायित्यबला स्वमूचिवान् उपकर्ण्यभवन्मुखच्युतं मधुनिष्यन्दिवचो मृगीदृशः प्रणयादयि वीक्षते वदनाब्जं शनकैर्गृहं गताः इति नन्वनुगृह्य वल्लवी विपिनातेषु पुरेव सञ्चरन् करुणाशिशिरो हरे हर त्वरयामे सकलामयावलिम्